मनोज्ञदिव्यकलश श्रीपाञ्चजन्यध्वज ज्ञानाब्जाङ्कुशकल्पचक्रविलसत्पादारविन्दद्वयम् लक्ष्मी दिव्यपदाम्बुजातयुगळी जाज्वल्यमानोल्लसत् लाक्षालक्षितवक्षसं सुशरणं श्रीवेङ्कटेशं भजे। सद्यो जातमनोज्ञपल्लवलसत्पाण्यम्बुजाभ्यां रमा बिभ्राणौ सभयं तु यस्य चरणौ संवाहने विक्लमम्। शीघ्रं किञ्च सरोरुहारुणतलौ मञ्जीरभूषोज्ज्वलौ तं देवं श्रितपारिजातमतुलं श्रीवेङ्कटेशं भजे। ब्रह्मेशादिकिरीटकोटिघटितप्रत्यग्रनानाविध श्रीमद्रत्नमहः प्ररोहणिकरैर्नीराजितश्रीपदम् आनन्दाख्यविमानदिव्यनिलये लक्ष्म्या सह क्रीडितम् साक्षात्।